ओम नमो भगवते वासुदेवाय। प्रथम स्कंदः अथाष्टादशोऽध्यायः। सूत उवाच यो वै द्रोण्यस्त्रविप्लुष्टो न मातुरुदरे मृतः अनुग्रहात् भगवतः कृष्णस्याद्भुतकर्मणः। ब्रह्मकोपोत्थिताद्यस्तु तच्छकात् प्राणविप्लवात् न सम्मोहोरुभयाद् भगवत्यर्पिताशयः। उत्सृज्य सर्वतः संगम विज्ञाताजितसंस्थितिः वैयासकेर्जहौ शिष्यो गंगायां स्वं कलेवरम्। नोत्तमश्लोकवार्तानां जुषतां तत्कथामृतं स्यात् सम्भ्रमोऽन्तकालेऽपि स्मरतां तत्पदाम्बुजम्। तावत् कलिर्न प्रभवेत् प्रविष्टोऽपीह सर्वतः यावदीशो महानुर्व्यामाभिमन्यव एकराट्। यस्मिन्नहनीयरिहेव भगवानुत्ससर्जगां तदैवेहानुवृत्तोषाव अधर्म प्रभवः कलिः। नानुद्वेष्टि कलिं सम्राट् सारंग इव सारभुक् कुशलान्यासु सिद्ध्यन्ति नेतराणि कृतानि यत्। किं नु बालेषु सूरेण कलिना धीरवीरुणा अप्रमत्तः प्रमत्तेषु यो वृको नृषुवर्तते। उपवर्णितमेतद्वः पुण्यं पारिचितं मया वासुदेव कथोपेतम् आख्यानं यद् पृच्छत। या यः कथा भगवतः कथनीयोरुकर्मणः गुणकर्माश्रया पुंभिः संसेव्यास्ता बभूषुभिः। ऋषयः ऊचु सूतजीवसमासौम्य शाश्वतीर्विशदं यशः यस्त्वं संससि कृष्णस्य मर्त्यानाममृतं हिनः। कर्मण्यस्मिन्नाश्वासे धूम्रात्मनां भवान् अपाययति गोविन्द पादपद्माशवं मधु। तुलयामलवेनापि न स्वर्गं न पुनर्भवं भगवत्सङ्गी सङ्गस्य मर्त्यानां किमुताशिषः। को नाम तृप्येद्रसवेत् कथायां महत्तमैकान्तपरायणस्य नान्तं गुणानां गुणस्य जगमुर्योगेश्वरो ये भवपाद्ममुख्यः। तन्नो भवान् वै भगवत्प्रधानो महत्तमैकान्तपरायणस्य हरेरुदारं चरितं विशुद्धं शुश्रूषतां नो वितनोतु विद्वन्। स वै महाभागवतः परीक्षिद् येनापवर्गाख्यमदब्रबुद्धि ज्ञानेन वैयासकिशब्दितेन भेजे खगेन्द्रध्वजपादमूलं। तन्नः परं पुण्यमसंवृतार्थम् आख्यानमत्यद्भुतयोगनिष्ठम् आख्यायनन्ताचरितोपपन्नं पारीक्षितं भागवताभिरामं। सूत उवाच अहो वयं जन्मभृतोऽद्ययास्म वृद्धानुवृत्त्यापि विलोमजाताः। दुष्कुल्यमाधिं विधुनोति शीघ्रं महत्तमानामविधानयोगः। कुतः पुनर्गृणतो नाम तस्य महत्तमैकान्तपरायणस्य योऽनन्तशक्तिर्भगवानन्तो महद्गुणत्वाद्यमनन्तमाहुः। एतावतालं ननु सूचितेन गुणैरसाम्यानतिशायनस्य हित्वेतरान् पार्थयतो विभूतिर्यस्याङ्घ्रिरेणुं जुषते न भीप्सुः। अतापि यत्पादनखावसृष्टं
जगद्भिरञ्चोपहृतार्हणाम्बः शेषं पुनत्यान्यतमो मुकुन्दात् को नाम लोके भगवत्पदार्थ यत्रानुरक्तः स सैव धीरा व्यपोय्य देहादिषु सङ्गमूढं व्रजन्ति तत्पारमहंस्यमन्त्यं यस्मिन् हिंसोपशमः स्वधर्मः अहं हि पृष्ठोर्यमणो भवद्भिराचक्ष आत्मावगमोऽत्र यावान् नभः पतन्त्यात्मशमं पतत्रिणस्तथा शमं विष्णुगतिं विपश्चितः एकदा धनुरुद्यम्य विचरन् मृगयां वने मृगाननुगतः श्रान्तः क्षुधितस्त्रसितो भृशम् जलाशयमचक्षाणः प्रविवेश तमाश्रमं ददर्श मुनिमासीनं शान्तं मीलितलोचनम् प्रतिरुद्धेन्द्रियप्राणमनोबुद्धिमुपारतं स्थानत्रयात् परं प्राप्तं ब्रह्मभूतमवेक्रियम् विप्रकीर्णजटाच्छन्नं रौरवेणाजिनेन च विशुष्यतालुरुदकं तथा भूतमयाचत अलब्धतृणभूम्यादि रसप्राप्तार्घ्यसूनृतः अवज्ञातमिवात्मानं मन्यमानश्चुकोपः अभूतपूर्वः सहसा क्षुत्रभ्यामर्दितात्मनः ब्राह्मणं प्रत्यभूद्ब्रह्मन् मत्सरो मन्युरेव च स तु ब्रह्मर्षेरंसे गताशु मुरगं वृषा विनिर्गच्छन् धनुष्कोट्या निधाय पुरमागमत् एष किं निवृत्ताशेष कर्णो मीलिते क्षणः मृषा समाधिराहोस्वित् किं नु स्याच्छत्रबन्धुभिः तस्य पुत्रोऽति तेजस्वी विहरन् बालकोर्भकैः राज्ञाघं प्रापितं तातं श्रुत्वा तत्रेदमब्रवीत् अहो अधर्मपालानां पीवनां भले भुजामिव स्वामिन्यगं यद्दाशानां द्वारपानां शुनामिव ब्राह्मणैः छत्रबन्धुर्हि गृहपालो निरूपितः स कथं तद्गृहे द्वास्थः स भाण्डं भोक्तुमर्हति कृष्णे गते भगवति शास्त्रयुत्पथगामिनां तद्भिन्नसेतूनध्याहं शास्मि पश्यत मे बलम् इत्युक्त्वा रोषतां राक्षो वयस्यान् ऋषिबालकः कौशिक्याप उपस्पृश्य वाग्वज्रं विससर्जः इति लङ्घितमर्यादं तच्छकः सप्तमेहनी दंक्षयन्ति स्म कुलाङ्गारं चोदितो मे तद्रुहम् ततोऽभ्येत्याश्रमं बालो गले सर्पकलेवरं पितरं वीक्ष्य दुःखार्तो मुक्तकण्ठोरुरोदः स वा आङ्गिरसो ब्रह्मन् श्रुत्वा सुतविलापनम् उन्मील्य सनकैर्नेत्रे दृष्ट्वा स्वांसे मृतोरगम् विसृज्यतं च पप्रच्छ वत्स कस्माद्दिरोदिषि केन वा ते प्रतिकृतम् इत्युक्तः स न्यवेदयत् निशम्य सप्तमतदर्हं नरेन्द्रं स ब्राह्मणो नात्मजमभ्यनन्दत् अहो बताहो महदद्यते कृतम् अल्पीयसि द्रोह उरुर्दमो धृतः न वै नृभिर्नरदेवं पराख्यं सम्मातुमर्हस्य विपक्वबुद्धे यत्तेजसा दुर्विषहेण गुप्ता विन्दन्ति भद्राण्यकुतो भया प्रजः
अलक्ष्यमाणे नरदेव नाम्नी रथाङ्गपाळा वयमङ्गलोकः तदा हि चौरप्रचुरो विनङ्क्ष त्यरक्ष्यमाणो विवरौतवत्सणात् तदध्यनः पापमुपैत्यनन्वयं यन्नष्टनाथस्य वसोर्विलम्पकात् परस्परं घ्नन्ति शपन्ति वृञ्जते पशून् स्त्रियोर्थान् पुरुदश्यवो जनाः तदार्यधर्मश्च विलीयते नृणां वर्णाश्रमाचारयुतस्त्रयीमयः ततोऽर्थकामाभिनिवेशितात्मनां शूनां कपीनामिव वर्णशङ्करः धर्मपालो नरपतिः स तु सम्राट् बृहच्छ्रवः साक्षान्महाभागवतो राजर्षिर्हयमेधयाट् क्षुत्रट् श्रमयुतो दीनो नैवास्मच्छापमर्हति अपापेषु स्वभृत्येषु बालेनापक्वबुद्धिना पापं कृतं तद्भगवान् सर्वात्मा क्षन्तुमर्हति तिरस्कृता विप्रलब्धः सप्ताह क्षिप्ता हता अपि नास्य तत्प्रतिकुर्वन्ति तद्भक्ताः प्रभवोऽपिः इति पुत्रकृताघेन सोऽनुतप्तो महामुनिः स्वयं विप्रकृतो राज्ञा नैवाघं तदचिन्तयत् प्रायशः साधवो लोके परैर्द्वन्द्वेषु योजिताः न व्यथन्ति न हृष्यन्ति यत आत्मा गुणाश्रयः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे विप्रशापोपलम्बनं नामाष्टादशोत्सवः। श्रीकृष्णार्पणमस्तु। ओं नमो भगवते वासुदेवाय।